लक्ष्मीमल्पकामिनीं एष्यां हिरण्यं विन्देयं कामस्वं पुरुषाणहम् अश्वपूर्वां रथमज्जामस्तिनादप्रभोरिणीं श्रियं देवीमुपह्वये श्रीमादेवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यस्याज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्नश्यतामृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तववृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तराय सभाया लक्ष्मी उपैतु मां देवसखः कीर्तिश्चमणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे श्रुतिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गरिणीम् ईश्वरीयं सर्वभूतानां तामिहोपह्वये श्रियं मनसः महाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रेतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्यजन्तु स्निग्धानि चिक्लीतवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यकर्णीं यस्यं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमल्पकामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वां विन्देयं पुरुषाणहम् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ क्लीं कामदेवाय प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि